पुराकाले एकस्मिन् सघने वने एकः विशालः अश्वत्थवृक्षः आसीत्। तस्मिन् वृक्षे एका चटका तस्याः पतेः च स्नेहेन निवसतः स्म। तयोः एकं लघुनीडम् आसीत्, तस्मिन् च तयोः प्रियाणि अण्डानि आसन्। तौ अतिप्रसन्नौ आस्ताम् यत् शीघ्रमेव तयोः कुक्कुटाः बहिः आगमिष्यन्ति। तस्मिन्नेव वने एकः प्रमत्तः गजः वसति स्म। सः स्वशक्तम् अतिगर्वितः आसीत्। यथा उक्तमपि विद्या विवादाय धनं मदाय, शक्तिः परेषां परिपीडनाय। खलस्य साधोर्विपरीतमेतद्, ज्ञानाय दानाय च रक्षणाय। अर्थात दुष्ट और सज्जन व्यक्तियों के आचरण में बहुत अंतर होता है। दुष्ट अपनी विद्या को बहस करने के लिए, धन घमंड के लिए और शक्ति दूसरों को सताने के लिए प्रयोग करते हैं। इसके विपरीत सज्जन अपनी विद्या का उपयोग ज्ञान बढ़ाने, धन दान करने और शक्ति का प्रयोग दूसरों की रक्षा करने में करते हैं। एकदा मध्याह्ने प्रचण्डे आतपे सः गजः छायार्थं तस्य वृक्षस्य अधः आगच्छत्, यत्र चटकायाः परिवारः वसति स्म। सः श्रान्तः आसीत्, क्रुद्धः च अपि आसीत्। सः शुण्डेन तां शाखाम् अधरत् यस्यां नीडमासीत्। कडक इति कृत्वा च तां त्रोटितवान्। नीडम् अधः अपतत्, सर्वाणि अण्डानि च भग्नानि। दैवयोगात् चटका तस्याः पतिः च उण्डीय गतौ, अन्यथा तौ अपि मृतौ अभविष्यताम्। स्वभग्नं गृहं नष्टानि अण्डानि च दृष्ट्वा चटका उच्चैः रोदितुम् आरभत। तदैव तत्र तयोः मित्रं काष्ठकूटः आगच्छत्। सः चटकां रुदतीं दृष्ट्वा अवदत्, मित्रे, रोदनेन किं भविष्यति? यत् जातं तत् जातम्। उक्तमपि नष्टं मृतम् अतिक्रान्तं नानुशोचन्ति पंडिताः, पंडितानां च मूर्खाणां विशेषोऽयं यतः स्मृतः। अर्थात बुद्धिमान लोग जो चीज नष्ट हो गई, मर गई या बीता हुआ कल है, उसका शोक दुख नहीं करते। यही तो बुद्धिमान और मूर्ख में अंतर होता है। मूर्ख रोता रहता है, बुद्धिमान आगे का रास्ता सोचता है। काष्ठकूटः पुनः अवदत्, अश्रूणि मार्जय, वयं तस्मात् दुष्टगजात् प्रतिशोधं ग्रहीष्यामः, किन्तु वयं लघवः स्मः, अतः अस्माभिः बुद्ध्या मित्रैः च कार्यं कर्तव्यम्। ते सर्वे स्वमित्रस्य मक्षिकायाः समीपे अगच्छन्, यस्याः नाम वीणारवा आसीत्। मक्षिका यदा वार्तां श्रुतवती तदा सा अवदत्, मम अपरं मित्रमस्ति, मण्डूकः, यः स्वदलस्य राजा च अस्ति। वयं सर्वे तस्य समीपं चलामः। यदा ते मण्डूकस्य समीपम् अगच्छन्, वार्तां च अकथयन्, तदा मण्डूकः अहसत्, अवदच्च, अरि तस्य गजस्य का गणना? यदा वयं मिलित्वा कार्यं करिष्यामः, तदा सः पर्वताकारः पशुः अपि धराशायी भविष्यति। यतोहि बहूनामपि असाराणां समवायो हि दुर्जयः। तृणैरावेष्ट्यते रज्जुर, येन गाः अपि बध्यते। अर्थात कमजोर और छोटी छोटी चीजें भी जब एक साथ मिल जाती हैं तो उन्हें हराना मुश्किल हो जाता है। जैसे कमजोर घास के तिनकों को बटकर जब रस्सी बनाई जाती है तो उससे बड़े बड़े हाथियों को भी बांधा जा सकता है। मण्डूक राजेन एका चतुरा योजना निर्मिता, सः सर्वान् तेषां कार्यम् अवबोधयत्। भगिनी मक्षिके, त्वं मध्याह्ने यदा गजः सुप्तः भवेत् तदा तस्य कर्णे मधुरस्वरेण गानं कुरु। यदा सः तव गाने मग्नः भूत्वा नेत्रे निमीलयिष्यति, तदा काष्ठकूटभ्रातः त्वं स्वतीक्ष्णचञ्च्वा तस्य नेत्रे स्फोटयिष्यसि। अन्धः भूत्वा यदा सः पिपासया व्याकुलः भविष्यति, तदा अहं स्वपरिवारेण सह एकस्य गभीरशुष्कगर्तस्य समीपे स्थित्वा टर्र टर्र शब्दं करिष्यामि। योजना निश्चिता अभवत्। अग्रिमे दिने मध्याह्ने मक्षिका गजस्य कर्णे भिन्न भिन्न इति गानम् आरभतवती। गजः अचिन्तयत् यत् कोऽपि ललनागीतं गायति, तस्मै रोचते स्म, सः च नेत्रे निमीलयत्। तदैव ठक् ठक् इति कृत्वा काष्ठकूटः वेगेन प्रहारम् अकरोत्, गजस्य नेत्रे च स्फोटितवान्। गजः वेदनया चीत्कारम् अकरोत्। सः अन्धः भूत्वा इतस्ततः धावितुम् आरभत। इदानीं गजः अन्धः आसीत्, मध्याह्नस्य तापेन तस्य महती पिपासा जायते स्म। सः जलम् अन्वेष्टुम् आरभत। तदैव तेन किञ्चित् दूरात् ध्वनिः श्रुतः,
टर्र टर्र टर्र। गजः अचिन्तयत् अहो मण्डूकाः वदन्ति अर्थात् तत्र अवश्यमेव जलेन पूर्णः तडागः भविष्यति। सः वेगेन तस्याः ध्वनेः दिशि अधावत्, किन्तु तत्र कोऽपि तडागः नासीत्। तत्र तु एकः गभीरः शुष्कः गर्तः आसीत् यस्य तटे मण्डूकाः उपविष्टाः आसन्। अन्धः गजः यथैव अग्रे गतः धडाम्, सः साक्षात् तस्मिन् गभीरे गर्ते अपतत्, तत्रैव च बद्धः अभवत्। एवं प्रकारेण लघुचटका स्वमित्रैः सह मिलित्वा तं विशालं गर्वितं गजं पराजितवती। कहा भी गया है, उपायेन हि यत् शक्यं न तत् शक्यं पराक्रमैः, श्रृंगालेन हतः हस्ती गच्छता पंकवर्त्मना। अर्थात जो काम बुद्धि से हो सकता है वह केवल ताकत से नहीं हो सकता। जैसे एक सियार ने दलदल में फंसाकर हाथी को मार दिया था, वैसे ही यहाँ बुद्धि का प्रयोग करके सभी ने हाथी से गौरैया का बदला ले लिया। भोमित्राणि युष्माकम् एषा कथा कीदृशी प्रतीता? कृपया अस्माकं यूट्यूब चैनलम् @mmv34666 लाइक शेयर सब्सक्राइब कुर्वन्तु।